जन्नीताडितावृशं कवित्वं तिष्ठति ब्रूहि हनिस्ये लत्तया रचेत् इति तद्वाक्यसन्त्रासाज्जनन्या पुत्रदुःखतः कूपे पातः रात्रौ तेन सा निधनं गता गोकर्णस्तीर्थयात्रार्थं निर्गतो योगसंस्थितः न दुःखं न सुखं तस्य न वैरी नापि बान्धवः धुन्धुकारी गृहे तिष्ठत् पञ्चपण्यवधूव्रतः अत्युग्रकर्मकर्ता च तत्पोषण विमूढधी एकदा कुलटास्तास्तु भूषणान्यभिलिप्सवः तदर्थं निर्गतो गेहात् कामान्धो मृत्युमस्मरन् यतस्ततश्च संहृत्य वित्तं बेस्व पुनर्गतः ताभ्यो यच्छत्सु वस्त्राणि भूषणानि कियन्ति च बहुवित्तचयं दृष्ट्वा रात्रौ नार्यो व्यचारयन् चौर्यं करोत्यसौ नित्य मदो राजा गृहीष्यति वित्तं हृत्वा पुनश्चैनं मार्यस्यति निश्चितम् अतोऽर्थगुप्तये गूढमस्माभिः किं न हन्यते निहत्यैनं गृहीत्वार्थं यास्यामो यत्र कुत्रचित् इति ता निश्चयं कृत्वा सुप्तं सम्बध्यरश्मिभिः पाशं कण्ठे निधायास्य तन्मृत्युमुपचक्रमुः त्वयितं न ममारासौ चिन्तायुक्तास्तदाभवन् तप्ताङ्गारसमूहांश्च तन्मुखे हि विचिक्षिपुः अग्निज्वालाति दुःखेन व्याकुलो निधनं गतः तं देहं मुचुर्गर्ते प्रायः साहसिका स्त्रियः न ज्ञातं तद् रहस्यं तु केनापीदं तथैव च लोकैः पृष्टा वदन्ति स्म दूरं यादप्रियो हि न आगमिष्यति वर्षेऽस्मिन् वित्तलोभविकर्षितः स्त्रीणां नैव तु विश्वासं दुष्टानां कारयेद्बुधः विश्वासे यः स्थितो मूढः स दुःखैः परिभूयते सुधामयं वचो यासां कामिनां रसवर्धनं हृदयं क्षरधाराभं प्रियः को नाम योषिता संहृत्य वित्तं तायाता पुलटा बहुभर्तिका धुन्धुकारी बभूवाथ महान् प्रेतः कुकर्मतः वात्यारूपधरो नित्यं धावन् दश दिशोऽन्तरं सीतात्तप परिक्लिष्टो निराहारः पिपासितः नलेभे शरणं क्वापि हा दैवेति मुहुर्वदन् कियत्कालेन गोकर्णो मृतं लोकादमुद्यत अनाथं तं विदित्वैव गया श्राद्धमचीकरत् यस्मिंस्तीर्थे तु संयाति तत्र श्राद्धमवर्तयत् एवं भ्रमन् स गोकर्णः स्वपुरं समुपेयिवान् रात्रौ गृहाङ्गणे सप्तुम् आगतो लक्षितः परैः तत्र सुप्तं स विज्ञाय धुन्धुकारी स्वबान्धवं निशीथे दर्शयामास महारौद्रतरं वपुः सकन्मे सः सकद्धस्ति सकच्च महिषोऽभवत् सकन्दः सकच्चाग्नि पुनश्च पुरुषोऽभवत् वैपरीत्यमिदं दृष्ट्वा गोकर्णो धैर्यसंयुतः अयं दुर्गतिकः कोऽपि निश्चित्याथ तमब्रवीत् गोकर्ण उवाच कस्त्वमुग्रतरो रात्रौ कुतो यातो दशामिमां किं वा प्रेतः पिशाचो वा राक्षसोऽसीति संसनः सूत उवाच एवं पृष्टस्तदा तेन रुरोधोच्चैः पुनः पुनः अशक्तो वचनोच्चारे संज्ञामात्रं चकारः ततोऽञ्जलौ जलं कृत्वा गोकर्णस्तमुदैरयत् प्रत्येकहतपापोऽसौ प्रवक्तुमुपचक्रमे प्रेत उवाच अहं भ्राता त्वदीयोऽस्मि धुन्धुकारीति नामतः स्वकीयेनैव दोषेण ब्रह्मत्वं नाशितं मया कर्मणो नास्ति संख्या मे महाज्ञाने विवर्तिनः लोकानां हिंसकः सोऽहं स्त्रीभिर्दुःखेन मारितः अतः प्रेतत्वमापन्नो दुर्दशां च वहाम्यहं वाताहारेण जीवामि दैवाधीनफलोदयात् अहो बन्धो कृपासिन्धो भ्रातर्मामाशुमोचय गोकर्णो वचनं श्रुत्वा तस्मै वाक्यमथाब्रवीत् गोकर्ण उवाच तदर्थं तु गया पिण्डो मया दत्तो विधानतः तत्कथं नैव मुक्तोऽसि ममाश्चर्यमिदं महत् गया साद्धान्न मुक्तिश्चेत् उपायो नापरस्त्विह किं विधेयं मया प्रेत तत्त्वं वद सविस्तरं प्रेत उवाच गया साद्धशतेनापि मुक्तिर्मे न भविष्यति उपायमपरं कञ्चित् त्वं विचारय साम्प्रतम् इति तद्वाक्यमाकर्ण्य गोकर्णो विस्मयं गतः शतसाध्यै न मुक्तिश्चेत् असाध्यं मोचनं तव इदानीं तु निजं स्थानम् आतिष्ठ प्रेत निर्भय त्वन्मुक्तिसाधकं किञ्चित् आचरिष्ये विचार्य च धुन्धुकारी निजस्थानं तेनादिष्टस्ततो गतः गोकर्णश्चिन्तयामास तां रात्रिं न तदत्यघात् प्रातस्तमागतं दृष्ट्वा लोकाः प्रीत्या समागताः तत्सर्वं कथितं तेन यज्जातं च यथा निशि विद्वांसो योगनिष्ठाश्च ज्ञानिनो ब्रह्मवादिनः तन्मुक्तिं नैव ते पश्यन्तः शास्त्रसञ्चयान् ततः सर्वैः सूर्यवाक्यं तन्मुक्तौ स्थापितं परं गोकर्णस्थं वनं चक्रे सूर्यवेगस्य वै तदा तुभ्यं नमो जगत्साक्षिन् ब्रूहि मे मुक्तिहेतुकं तच्छ्रुत्वा दूरतः सूर्यः स्फुटं
इत्यभ्यभासत। श्रीमद्भागवतान् मुक्ति सप्ताहं वचन वाचनं कुरु इति सूर्यवचः सर्वैः धर्मरूपं तु विस्तृतम्। सर्वे ब्रुवन् प्रयत्नेन कर्तव्यं सुकरं तिदं गोकर्णो निश्चयं गत्वा वाचनार्थं प्रवर्तितः। तत्र संसवणार्थाय देशग्रामार्जनायुः पंग्वन्धवृद्धमन्दाश्च तेऽपि पापक्षयाय वै। समाजस्तु महान् जातो देवविस्मयकारकः यदैवासनमास्थाय गोकर्णो कथयत् कथां। सप्रेतोऽपि तदायात स्थानं पश्यन्नितस्ततः सप्तगन्धि त्वं तत्र पश्यत् कीचकमुच्छितं तन्मूलच्छित्रमाविश्य श्रवणार्थं स्थितो येसौ वातरूपी स्थितं कर्तुमशक्तो वंशमाविशत्। वैष्णवं ब्राह्मणं मुख्यं श्रोतारं परिकल्प्य सः प्रथमस्कन्धतः स्पष्टम् आख्यानं धेनुजोऽकरोत्। दिनान्ते रक्षिता गाथा तदा चित्रं बभूवः वंशैकग्रन्थिभेदो भूत् सशब्दं पश्यतां सतां। द्वितीयेन्हि तथा सायं द्वितीयग्रन्थिभेदनं तृतीयेन्हि तथा सायं तृतीयग्रन्थिभेदनम् एवं सप्तदिनैश्चैव सप्तग्रन्थिविभेदनं कृत्वा स द्वादशस्कन्ध श्रवणात् प्रेततां जहौ। दिव्यरूपधरो जातस्तुलसीदाममण्डितः पीतवासा घनश्यामो मुकुटिकुण्डलान्वितः नाम भ्रातरं सद्यो गोकर्णमिति चाब्रवीत्। त्वयाहं मोचितो बन्धो कृपया प्रेतकश्मलात्। धन्या भागवती वार्ता प्रेतपीडाविनाशिनी सप्ताहोऽपि तथा धन्यः कृष्णलोकफलप्रदः। कम्पन्ते सर्वपापानि सप्ताहश्रवणे स्थिते अस्माकं प्रलयं सद्यः कथा चेयं करिष्यति। आर्द्रं स्वस्कं लघुस्थूलं वाङ्मनः कर्मभिकृतं श्रवणं विदहेत् पापं पावकः समिधो यथा। अस्मिन् वै भारते वर्षे सूरभिर्देव संसदि अकथा साविणां पुंसां निष्फलं जन्म कीर्तितं। किं मोहतो रक्षितेन सुपुष्टेन बलीयसा अध्रुवेण शरीरेण शुकशास्त्रकथां विना। अस्थिस्तम्भं स्नायुबद्धं मासशोणितलेपितं चर्मावनद्धं दुर्गन्धं पात्रं मूत्रपुरीशयो जराशोकविपाकार्तं रोगमन्दिरमातुरं स्फूरं दुर्धरं दुष्टं सदोषं क्षणभङ्गुरं क्रमिविड्भस्मसंज्ञान्तं शरीरमिति वर्णितम् अस्थिरेण स्थिरं कर्म कुतोऽयं साधयेन्नहि। यत्प्रातः संस्कृतं चान्नं सायं तच्च विनश्यति तदीयरससम्पुष्टे काये का नाम नित्यता। सप्ताहश्रवणालोके प्राप्यते निकटे हरिः अतो दोषनिवृत्त्यर्थम् एतदेव हि साधनं। बुद्बुदा इव तोयेषु मशका इव जन्तुषु जायन्ते मरणायैव कथाश्रवणवर्जिता। जडस्य शुष्कवंशस्य यत्र ग्रन्थिविभेदनं चित्तं किमु तदा चित्त ग्रन्थिभेदः कथासवा। विद्यते हृदयग्रन्थिश्छिद्यन्ते सर्वसंशयाः क्षीयन्ते चास्य कर्माणि सप्ताहश्रवणे कृते। संसारकर्दमाले प्रक्षालनपटीयसि तथा तीर्थे स्थिते चित्ते मुक्तिरेव बुधैः स्मृता। एवं भवति वै तस्मिन् विमानमागमत्तदा वैकुण्ठवासिभिर्युक्तं प्रस्फुरद्दीप्तिमण्डलं सर्वेषां पश्यतां भेजे विमानं धुन्धुलीसुता। विमाने वैष्णवान् वीक्ष्य गोकर्णो वाक्यमब्रवीत्। गोकर्ण उवाच अत्रैव बहवः सन्ति श्रोतारो मम निर्मलाः आनीतानि विमानानि न तेषां युगपत्कुतः। श्रवणं समभागेन सर्वेषां यदश्यते फलभेदः कुतो जातः प्रब्रुवन्तो हरिप्रिया। हरिदास ऊचुः श्रवणस्य विभेदेन फलभेदोऽत्र संस्थितः श्रवणं तु कृतं सर्वैर्न तथा मननं कृतं फलभेदस्ततो जातो भजनादपि मानद। सप्तरात्रमुपोस्यैव प्रेतेन श्रवणं कृतं मननादि तथा तेन स्थिरचित्ते कृतं भ्रशम् अदृढं च हतं ज्ञानं प्रमादेन हतं सुतं संदिग्धो हि हतो मन्तो व्यग्रचित्तो हतो जपः अवैष्णवो हतो देशो हतं साधपात्रकं हतमश्रोत्रिये दानम् अनाचारं हतं कुलं विश्वासो गुरुवाक्येषु स्वस्मिन् दीनत्वभावना मनोदोषयश्चैव कथायां निश्चलामति। एवमादिकृतं चेत् स्यात् तदा वै श्रवणे फलं पुनः सवान्ते सर्वेषां वैकुण्ठे वसतिर्ध्रुवं गोकर्ण तव गोविन्दो गोलोकं दास्यति स्वयम्। एवमुक्त्वा युः सर्वे वैकुण्ठं हरिकीर्तना श्रावणे मासि गोकर्ण कथामुचे तथा पुनः। सप्तरात्रवतीं भूय श्रवणं तैः कृतं पुनः कथा समाप्तौ यज्जातं सूयतां तच्च नारदा युवानैः सह भक्तैश्च हैराविर्बभूवः। जय शब्दा नमः शब्दास्तत्रासन् बृहवस्तदा पाञ्चजन्यध्वनिं चक्रे हर्षात् तत्र स्वयं हरि गोकर्णं तु समालिङ्ग्याक्रोत्स्वसदिशं हरि श्रोत्रिन्यान् घनश्यामान् पीतकौशेयवाससः किरीटिनः कुण्डलिनस्तथा चक्रे हरिक्षणात्
किरीटिनः कुण्डलिनस्तथा चक्रे हरिक्षणात् तद्ग्रामे ये स्थिता जीवा आस्वचाण्डालजातयः विमाने स्थापितास्तेऽपि गोकर्णकृपया तदा प्रेषिता हि लोके ते यत्र गच्छन्ति योगिना गोकर्णेन स गोपालो गोलोकं गोपवल्लभं कथाश्रवणतः प्रीतो निर्ययौ भक्तवत्सलः अयोध्यावासिनः पूर्वं यथा रामेण संगता तथा कृष्णेन ते नीता गोलोकं योगिदुर्लभं तत्र सूर्यस्य सोमस्य सिद्धानां न गतिः कदा तं लोकं विगतास्ते तु श्रीमद्भागवतश्रवात् भ्रूमोऽत्र ते किं फलवृन्दमुज्ज्वलं सप्ताहे यज्ञेन कथासु सञ्चितं कर्णेन गोकर्णकथाक्षरो यै पीतश्च ते गर्भगता न भूयः वातामुपर्णाशनदेहशोषणैः स्तपोभिरुग्रैश्चिर कालसञ्चितैः योगैश्च संयान्ति न तां गतिं वै सप्ताहगाथा श्रवणेन यान्ति याम् इतिहासमिमं पुण्यं शाण्डिल्योऽपि मुनीश्वरः पठते चित्रकूटस्थो ब्रह्मानन्दपरिप्लुतः आख्यानमेतत् परमं पवित्रं सुतं सकद्वै विदहेदघौघं साध्ये प्रयुक्तं पितृतृप्तिमावहे नित्यं सुपाठात् अपुनर्भवं च इति श्री पद्मपुराणे उत्तरखंडे श्रीमद्भागवत महात्म्ये गोकर्णमोक्षवर्णन नाम पंचमः श्री कृष्णार्पणमस्तु। आज की कथा यही तक संस्कृत में, इसके आगे की कल कथा होगी।